श्रीरविसप्ततिरहस्यनाम स्तोत्रम्। हंसो भानुः सहस्रांशुस्तपनस्तापनो रविः विकर्तनो विवस्वांश्च विश्वकर्मा विभावसुः। विश्वरूपो विश्वकर्ता मार्तण्डो मिहिरोंशुमान् आदित्यश्चोष्णगुः सूर्योर्यमा प्रत्नो दिवाकरः। द्वादशात्मा सप्तहयो भास्करो हस्करो खगः। सूरः प्रभाकरः श्रीमान् लोकचक्षुर्ग्रहेश्वरः। त्रिलोकेशो लोकसाक्षी तमोरिः शाश्वतः शुचिः। गभस्तिहस्तस्तीव्रांशुस्तरणिः सुमहोरणिः। द्युमणिर्हरिदश्वूर्को हानुमान् भयनाशनः। छन्दोश्वो वेदवेद्यश्च भास्वान् पूषा वृषा कपिः। एकचक्ररथो मित्रो मन्देहारिस्तमिस्रः। दैत्यः पापहर्ता च धर्मो धर्मप्रकाशकः। दोषघ्नः चित्रभानुश्च कलिघ्नस्तारक्ष्यवाहनः। दिक्पतिः पद्मनीनाथः कुशेशयकरो हरिः। धर्मरश्मिर्दुर्निरीक्ष्यश् चाण्डांशुः कश्यपात्मजः। एभिः सप्ततिसङ्ख्याकैः पुण्यैः सूर्यस्य नामभिः। हंसो भानुः सहस्रांशुस्तपनस्तापनो रविः विकर्तनो विवस्वांश्च विश्वकर्मा विभावसुः। विश्वरूपो विश्वकर्ता मार्तण्डो मिहिरोंशुमान् आदित्यश्चोष्णगुः सूर्योर्यमा प्रत्नो दिवाकरः। द्वादशात्मा सप्तहयो भास्करो हस्करो खगः। सूरः प्रभाकरः श्रीमान् लोकचक्षुर्ग्रहेश्वरः। त्रिलोकेशो लोकसाक्षी तमोरिः शाश्वतः शुचिः। गभस्तिहस्तस्तीव्रांशुस्तरणिः सुमहोरणिः। द्युमणिर्हरिदश्वूर्को हानुमान् भयनाशनः। छन्दोश्वो वेदवेद्यश्च भास्वान् पूषा वृषा कपिः। एकचक्ररथो मित्रो मन्देहारिस्तमिस्रः। दैत्यः पापहर्ता च धर्मो धर्मप्रकाशकः। दोषघ्नः चित्रभानुश्च कलिघ्नस्तारक्ष्यवाहनः। दिक्पतिः पद्मनीनाथः कुशेशयकरो हरिः। धर्मरश्मिर्दुर्निरीक्ष्यश् चाण्डांशुः कश्यपात्मजः। एभिः सप्ततिसङ्ख्याकैः पुण्यैः सूर्यस्य नामभिः। हंसो भानुः सहस्रांशुस्तपनस्तापनो रविः विकर्तनो विवस्वांश्च विश्वकर्मा विभावसुः। विश्वरूपो विश्वकर्ता मार्तण्डो मिहिरोंशुमान् आदित्यश्चोष्णगुः सूर्योर्यमा प्रत्नो दिवाकरः। द्वादशात्मा सप्तहयो भास्करो हस्करो खगः। सूरः प्रभाकरः श्रीमान् लोकचक्षुर्ग्रहेश्वरः। त्रिलोकेशो लोकसाक्षी तमोरिः शाश्वतः शुचिः। गभस्तिहस्तस्तीव्रांशुस्तरणिः सुमहोरणिः। द्युमणिर्हरिदश्वूर्को हानुमान् भयनाशनः। छन्दोश्वो वेदवेद्यश्च भास्वान् पूषा वृषा कपिः। एकचक्ररथो मित्रो मन्देहारिस्तमिस्रः। दैत्यः पापहर्ता च धर्मो धर्मप्रकाशकः। दोषघ्नः चित्रभानुश्च कलिघ्नस्तारक्ष्यवाहनः। दिक्पतिः पद्मनीनाथः कुशेशयकरो हरिः। धर्मरश्मिर्दुर्निरीक्ष्यश् चाण्डांशुः कश्यपात्मजः। एभिः सप्ततिसङ्ख्याकैः पुण्यैः सूर्यस्य नामभिः। हंसो भानुः सहस्रांशुस्तपनस्तापनो रविः विकर्तनो विवस्वांश्च
विश्वकर्मा विभावसुः विश्वरूपो विश्वकर्ता मार्तण्डो मिहिरोंशुमान् आदित्यश्चोष्णगुः सूर्योर्यमाव्रत्नो दिवाकरः द्वादशात्मा सप्तहयो भास्करो हस्करो खगः सूरः प्रभाकरः श्रीमान् लोकचक्षुर्ग्रहेश्वरः त्रिलोकेशो लोकसाक्षी तमोरिः शाश्वतः शुचिः गभस्तिहस्तस्तीव्रांशुस्तरणिः सुमहोरणिः द्युमणिर्हरिदश्वोर्को भानुमान् भयनाशनः छन्दोश्वो वेदवेद्यश्च भास्वान् पौषा वृषा कपिः एकचक्ररथो मित्रो मन्देहारिस्तमिस्रः दैत्यः पापहर्ता च धर्मो धर्मप्रकाशकः दोषघ्नः चित्रभानुश्च कलिघ्नस्तारक्ष्यवाहनः दिक्पतिः पद्मनीनाथः कुशेशयकरो हरिः धर्मरश्मिर्दुर्निरीक्ष्यश् चाण्डांशुः कश्यपात्मजः एभिः सप्ततिसङ्ख्याकैः पुण्यैः सूर्यस्य नामभिः हंसो भानुः सहस्रांशुस्तपनस्तापनो रविः विकर्तनो विवस्वांश्च विश्वकर्मा विभावसुः विश्वरूपो विश्वकर्ता मार्तण्डो मिहिरोंशुमान् आदित्यश्चोष्णगुः सूर्योर्यमाव्रत्नो दिवाकरः द्वादशात्मा सप्तहयो भास्करो हस्करो खगः सूरः प्रभाकरः श्रीमान् लोकचक्षुर्ग्रहेश्वरः त्रिलोकेशो लोकसाक्षी तमोरिः शाश्वतः शुचिः गभस्तिहस्तस्तीव्रांशुस्तरणिः सुमहोरणिः द्युमणिर्हरिदश्वोर्को भानुमान् भयनाशनः छन्दोश्वो वेदवेद्यश्च भास्वान् पौषा वृषा कपिः एकचक्ररथो मित्रो मन्देहारिस्तमिस्रः दैत्यः पापहर्ता च धर्मो धर्मप्रकाशकः दोषघ्नः चित्रभानुश्च कलिघ्नस्तारक्ष्यवाहनः दिक्पतिः पद्मनीनाथः कुशेशयकरो हरिः धर्मरश्मिर्दुर्निरीक्ष्यश् चाण्डांशुः कश्यपात्मजः एभिः सप्ततिसङ्ख्याकैः पुण्यैः सूर्यस्य नामभिः हंसो भानुः सहस्रांशुस्तपनस्तापनो रविः विकर्तनो विवस्वांश्च विश्वकर्मा विभावसुः विश्वरूपो विश्वकर्ता मार्तण्डो मिहिरोंशुमान् आदित्यश्चोष्णगुः सूर्योर्यमाव्रत्नो दिवाकरः द्वादशात्मा सप्तहयो भास्करो हस्करो खगः सूरः प्रभाकरः श्रीमान् लोकचक्षुर्ग्रहेश्वरः त्रिलोकेशो लोकसाक्षी तमोरिः शाश्वतः शुचिः गभस्तिहस्तस्तीव्रांशुस्तरणिः सुमहोरणिः द्युमणिर्हरिदश्वोर्को भानुमान् भयनाशनः छन्दोश्वो वेदवेद्यश्च भास्वान् पौषा वृषा कपिः एकचक्ररथो मित्रो मन्देहारिस्तमिस्रः दैत्यः पापहर्ता च धर्मो धर्मप्रकाशकः दोषघ्नः चित्रभानुश्च कलिघ्नस्तारक्ष्यवाहनः दिक्पतिः पद्मनीनाथः कुशेशयकरो हरिः धर्मरश्मिर्दुर्निरीक्ष्यश् चाण्डांशुः कश्यपात्मजः एभिः सप्ततिसङ्ख्याकैः पुण्यैः सूर्यस्य नामभिः हंसो भानुः सहस्रांशुस्तपनस्तापनो रविः विकर्तनो विवस्वांश्च विश्वकर्मा विभावसुः विश्वरूपो विश्वकर्ता मार्तण्डो मिहिरोंशुमान् आदित्यश्चोष्णगुः सूर्योर्यमाव्रत्नो
यमाब्रध्नो दिवाकरः द्वादशात्मा सप्तहयो भास्करो हस्करो खगः सूरः प्रभाकरः श्रीमान् लोकचक्षुर्ग्रहेश्वरः त्रिलोकेशो लोकसाक्षी तमोरिः शाश्वतः शुचिः गभस्तिहस्तस्तीव्रांशुस्तरणिः सुमहोरणिः द्युमणिर्हरिदश्वोर्को भानुमान् भयनाशनः छन्दोश्वो वेदवेद्यश्च भास्वान् पौषा वृषा कपिः एकचक्ररथो मित्रो मन्देहारिस्तमिस्रः दैत्यः पापहर्ता च धर्मो धर्मप्रकाशकः दोषघ्नः चित्रभानुश्च कलिघ्नस्तारक्ष्यवाहनः दिक्पतिः पद्मनीनाथः कुशेशयकरो हरिः घर्मरश्मिर्दुर्निरीक्ष्यश् चाण्डांशुः कश्यपात्मजः एभिः सप्ततिसङ्ख्याकैः पुण्यैः सूर्यस्य नामभिः हंसो भानुः सहस्रांशुस्तपनस्तापनो रविः विकर्तनो विवस्वांश्च विश्वकर्मा विभावसुः विश्वरूपो विश्वकर्ता मार्तण्डो मिहिरोंशुमान् आदित्यश्चोष्णगुः सूर्योर्यमाब्रध्नो दिवाकरः द्वादशात्मा सप्तहयो भास्करो हस्करो खगः सूरः प्रभाकरः श्रीमान् लोकचक्षुर्ग्रहेश्वरः त्रिलोकेशो लोकसाक्षी तमोरिः शाश्वतः शुचिः गभस्तिहस्तस्तीव्रांशुस्तरणिः सुमहोरणिः द्युमणिर्हरिदश्वोर्को भानुमान् भयनाशनः छन्दोश्वो वेदवेद्यश्च भास्वान् पौषा वृषा कपिः एकचक्ररथो मित्रो मन्देहारिस्तमिस्रः दैत्यः पापहर्ता च धर्मो धर्मप्रकाशकः दोषघ्नः चित्रभानुश्च कलिघ्नस्तारक्ष्यवाहनः दिक्पतिः पद्मनीनाथः कुशेशयकरो हरिः घर्मरश्मिर्दुर्निरीक्ष्यश् चाण्डांशुः कश्यपात्मजः एभिः सप्ततिसङ्ख्याकैः पुण्यैः सूर्यस्य नामभिः हंसो भानुः सहस्रांशुस्तपनस्तापनो रविः विकर्तनो विवस्वांश्च विश्वकर्मा विभावसुः विश्वरूपो विश्वकर्ता मार्तण्डो मिहिरोंशुमान् आदित्यश्चोष्णगुः सूर्योर्यमाब्रध्नो दिवाकरः द्वादशात्मा सप्तहयो भास्करो हस्करो खगः सूरः प्रभाकरः श्रीमान् लोकचक्षुर्ग्रहेश्वरः त्रिलोकेशो लोकसाक्षी तमोरिः शाश्वतः शुचिः गभस्तिहस्तस्तीव्रांशुस्तरणिः सुमहोरणिः द्युमणिर्हरिदश्वोर्को भानुमान् भयनाशनः छन्दोश्वो वेदवेद्यश्च भास्वान् पौषा वृषा कपिः एकचक्ररथो मित्रो मन्देहारिस्तमिस्रः दैत्यः पापहर्ता च धर्मो धर्मप्रकाशकः दोषघ्नः चित्रभानुश्च कलिघ्नस्तारक्ष्यवाहनः दिक्पतिः पद्मनीनाथः कुशेशयकरो हरिः घर्मरश्मिर्दुर्निरीक्ष्यश् चाण्डांशुः कश्यपात्मजः एभिः सप्ततिसङ्ख्याकैः पुण्यैः सूर्यस्य नामभिः हंसो भानुः सहस्रांशुस्तपनस्तापनो रविः विकर्तनो विवस्वांश्च विश्वकर्मा विभावसुः विश्वरूपो विश्वकर्ता मार्तण्डो मिहिरोंशुमान् आदित्यश्चोष्णगुः सूर्योर्यमाब्रध्नो दिवाकरः द्वादशात्मा सप्तहयो भास्करो हस्करो खगः सूरः प्रभाकरः श्रीमान्
लोकचक्षुर्ग्रहेश्वरः त्रिलोकेशो लोकसाक्षी तमोरिः शाश्वतः शुचिः गभस्तिहस्तस्तीव्रांशुस्तरणिः सुमहोरणिः द्युमणिर्हरिदश्वोर्को भानुमान् भयनाशनः छन्दोश्वो वेदवेद्यश्च भास्वान् पौषा वृषा कपिः एकचक्ररथो मित्रो मन्देहारिस्तमिस्रः दैत्यः पापहर्ता च धर्मो धर्मप्रकाशकः दोषघ्नः चित्रभानुश्च कलिघ्नस्तारक्ष्यवाहनः दिक्पतिः पद्मनीनाथः कुशेशयकरो हरिः घर्मरश्मिर्दुर्निरीक्ष्यश् चाण्डांशुः कश्यपात्मजः एभिः सप्ततिसङ्ख्याकैः पुण्यैः सूर्यस्य नामभिः हंसो भानुः सहस्रांशुस्तपनस्तापनो रविः विकर्तनो विवस्वांश्च विश्वकर्मा विभावसुः विश्वरूपो विश्वकर्ता मार्तण्डो मिहिरोंशुमान् आदित्यश्चोष्णकुः सूर्योर्यमाव्रत्नो दिवाकरः द्वादशात्मा सप्तहयो भास्करो हस्करो खगः सूरः प्रभाकरः श्रीमान् लोकचक्षुर्ग्रहेश्वरः त्रिलोकेशो लोकसाक्षी तमोरिः शाश्वतः शुचिः गभस्तिहस्तस्तीव्रांशुस्तरणिः सुमहोरणिः द्युमणिर्हरिदश्वोर्को भानुमान् भयनाशनः छन्दोश्वो वेदवेद्यश्च भास्वान् पौषा वृषा कपिः एकचक्ररथो मित्रो मन्देहारिस्तमिस्रः दैत्यः पापहर्ता च धर्मो धर्मप्रकाशकः दोषघ्नः चित्रभानुश्च कलिघ्नस्तारक्ष्यवाहनः दिक्पतिः पद्मनीनाथः कुशेशयकरो हरिः घर्मरश्मिर्दुर्निरीक्ष्यश् चाण्डांशुः कश्यपात्मजः एभिः सप्ततिसङ्ख्याकैः पुण्यैः सूर्यस्य नामभिः हंसो भानुः सहस्रांशुस्तपनस्तापनो रविः विकर्तनो विवस्वांश्च विश्वकर्मा विभावसुः विश्वरूपो विश्वकर्ता मार्तण्डो मिहिरोंशुमान् आदित्यश्चोष्णकुः सूर्योर्यमाव्रत्नो दिवाकरः द्वादशात्मा सप्तहयो भास्करो हस्करो खगः सूरः प्रभाकरः श्रीमान् लोकचक्षुर्ग्रहेश्वरः त्रिलोकेशो लोकसाक्षी तमोरिः शाश्वतः शुचिः गभस्तिहस्तस्तीव्रांशुस्तरणिः सुमहोरणिः द्युमणिर्हरिदश्वोर्को भानुमान् भयनाशनः छन्दोश्वो वेदवेद्यश्च भास्वान् पौषा वृषा कपिः एकचक्ररथो मित्रो मन्देहारिस्तमिस्रः दैत्यः पापहर्ता च धर्मो धर्मप्रकाशकः दोषघ्नः चित्रभानुश्च कलिघ्नस्तारक्ष्यवाहनः दिक्पतिः पद्मनीनाथः कुशेशयकरो हरिः घर्मरश्मिर्दुर्निरीक्ष्यश् चाण्डांशुः कश्यपात्मजः एभिः सप्ततिसङ्ख्याकैः पुण्यैः सूर्यस्य नामभिः हंसो भानुः सहस्रांशुस्तपनस्तापनो रविः विकर्तनो विवस्वांश्च विश्वकर्मा विभावसुः विश्वरूपो विश्वकर्ता मार्तण्डो मिहिरोंशुमान् आदित्यश्चोष्णकुः सूर्योर्यमाव्रत्नो दिवाकरः द्वादशात्मा सप्तहयो भास्करो हस्करो खगः सूरः प्रभाकरः श्रीमान् लोकचक्षुर्ग्रहेश्वरः त्रिलोकेशो लोकसाक्षी तमोरिः शाश्वतः शुचिः गभस्तिहस्तस्तीव्रांशुस्तरणिः सुमहोरणिः
द्युमणिर्हरिदश्वोर्को भानुमान् भयनाशनः छन्दोऽश्वो वेदवेद्यश्च भास्वान् पूषा वृषा कपिः एकचक्ररथो मित्रो मन्देहारिस्तमिस्रः दैत्यः पापहर्ता च धर्मो धर्मप्रकाशकः दोषघ्नः चित्रभानुश्च कलिघ्नस्तारक्ष्यवाहनः दिक्पतिः पद्मनीनाथः कुशेशयकरो हरिः घर्मरश्मिर्दुर्निरीक्ष्यश् चाण्डांशुः कश्यपात्मजः एभिः सप्ततिसङ्ख्याकैः पुण्यैः सूर्यस्य नामभिः हंसो भानुः सहस्रांशुस्तपनस्तापनो रविः विकर्तनो विवस्वांश्च विश्वकर्मा विभावसुः विश्वरूपो विश्वकर्ता मार्तण्डो मिहिरोंशुमान् आदित्यश्चोष्णगुः सूर्योर्यमाव्रत्नो दिवाकरः द्वादशात्मा सप्तहयो भास्करो हस्करो खगः सूरः प्रभाकरः श्रीमान् लोकचक्षुर्ग्रहेश्वरः त्रिलोकेशो लोकसाक्षी तमोरिः शाश्वतः शुचिः गभस्तिहस्तस्तीव्रांशुस्तरणिः सुमहोरणिः द्युमणिर्हरिदश्वोर्को भानुमान् भयनाशनः छन्दोऽश्वो वेदवेद्यश्च भास्वान् पूषा वृषा कपिः एकचक्ररथो मित्रो मन्देहारिस्तमिस्रः दैत्यः पापहर्ता च धर्मो धर्मप्रकाशकः दोषघ्नः चित्रभानुश्च कलिघ्नस्तारक्ष्यवाहनः दिक्पतिः पद्मनीनाथः कुशेशयकरो हरिः घर्मरश्मिर्दुर्निरीक्ष्यश् चाण्डांशुः कश्यपात्मजः एभिः सप्ततिसङ्ख्याकैः पुण्यैः सूर्यस्य नामभिः हंसो भानुः सहस्रांशुस्तपनस्तापनो रविः विकर्तनो विवस्वांश्च विश्वकर्मा विभावसुः विश्वरूपो विश्वकर्ता मार्तण्डो मिहिरोंशुमान् आदित्यश्चोष्णगुः सूर्योर्यमाव्रत्नो दिवाकरः द्वादशात्मा सप्तहयो भास्करो हस्करो खगः सूरः प्रभाकरः श्रीमान् लोकचक्षुर्ग्रहेश्वरः त्रिलोकेशो लोकसाक्षी तमोरिः शाश्वतः शुचिः गभस्तिहस्तस्तीव्रांशुस्तरणिः सुमहोरणिः द्युमणिर्हरिदश्वोर्को भानुमान् भयनाशनः छन्दोऽश्वो वेदवेद्यश्च भास्वान् पूषा वृषा कपिः एकचक्ररथो मित्रो मन्देहारिस्तमिस्रः दैत्यः पापहर्ता च धर्मो धर्मप्रकाशकः दोषघ्नः चित्रभानुश्च कलिघ्नस्तारक्ष्यवाहनः दिक्पतिः पद्मनीनाथः कुशेशयकरो हरिः घर्मरश्मिर्दुर्निरीक्ष्यश् चाण्डांशुः कश्यपात्मजः एभिः सप्ततिसङ्ख्याकैः पुण्यैः सूर्यस्य नामभिः हंसो भानुः सहस्रांशुस्तपनस्तापनो रविः विकर्तनो विवस्वांश्च विश्वकर्मा विभावसुः विश्वरूपो विश्वकर्ता मार्तण्डो मिहिरोंशुमान् आदित्यश्चोष्णगुः सूर्योर्यमाव्रत्नो दिवाकरः द्वादशात्मा सप्तहयो भास्करो हस्करो खगः सूरः प्रभाकरः श्रीमान् लोकचक्षुर्ग्रहेश्वरः त्रिलोकेशो लोकसाक्षी तमोरिः शाश्वतः शुचिः गभस्तिहस्तस्तीव्रांशुस्तरणिः सुमहोरणिः द्युमणिर्हरिदश्वोर्को भानुमान् भयनाशनः छन्दोऽश्वो वेदवेद्यश्च भास्वान् पूषा वृषा कपिः
एकचक्ररथो मित्रो मन्देहारिस्तमिस्रः दैत्यः पापहर्ता च धर्मो धर्मप्रकाशकः दोषघ्नः चित्रभानुश्च कलिघ्नस्तारक्ष्यवाहनः दिक्पतिः पद्मनीनाथः कुशेशयकरो हरिः धर्मरश्मिर्दुर्निरीक्ष्यश् चाण्डांशुः कश्यपात्मजः एभिः सप्ततिसङ्ख्याकैः पुण्यैः सूर्यस्य नामभिः हंसो भानुः सहस्रांशुस्तपनस्तापनो रविः विकर्तनो विवस्वांश्च विश्वकर्मा विभावसुः विश्वरूपो विश्वकर्ता मार्तण्डो मिहिरोंशुमान् आदित्यश्चोष्णगुः सूर्योर्यमाव्रत्नो दिवाकरः द्वादशात्मा सप्तहयो भास्करो हस्करो खगः सूरः प्रभाकरः श्रीमान् लोकचक्षुर्ग्रहेश्वरः त्रिलोकेशो लोकसाक्षी तमोरिः शाश्वतः शुचिः गभस्तिहस्तस्तीव्रांशुस्तरणिः सुमहोरणिः द्युमणिर्हरिदश्वोर्को भानुमान् भयनाशनः छन्दोश्वो वेदवेद्यश्च भास्वान् पूषा वृषा कपिः एकचक्ररथो मित्रो मन्देहारिस्तमिस्रः दैत्यः पापहर्ता च धर्मो धर्मप्रकाशकः दोषघ्नः चित्रभानुश्च कलिघ्नस्तारक्ष्यवाहनः दिक्पतिः पद्मनीनाथः कुशेशयकरो हरिः धर्मरश्मिर्दुर्निरीक्ष्यश् चाण्डांशुः कश्यपात्मजः एभिः सप्ततिसङ्ख्याकैः पुण्यैः सूर्यस्य नामभिः हंसो भानुः सहस्रांशुस्तपनस्तापनो रविः विकर्तनो विवस्वांश्च विश्वकर्मा विभावसुः विश्वरूपो विश्वकर्ता मार्तण्डो मिहिरोंशुमान् आदित्यश्चोष्णगुः सूर्योर्यमाव्रत्नो दिवाकरः द्वादशात्मा सप्तहयो भास्करो हस्करो खगः सूरः प्रभाकरः श्रीमान् लोकचक्षुर्ग्रहेश्वरः त्रिलोकेशो लोकसाक्षी तमोरिः शाश्वतः शुचिः गभस्तिहस्तस्तीव्रांशुस्तरणिः सुमहोरणिः द्युमणिर्हरिदश्वोर्को भानुमान् भयनाशनः छन्दोश्वो वेदवेद्यश्च भास्वान् पूषा वृषा कपिः एकचक्ररथो मित्रो मन्देहारिस्तमिस्रः दैत्यः पापहर्ता च धर्मो धर्मप्रकाशकः दोषघ्नः चित्रभानुश्च कलिघ्नस्तारक्ष्यवाहनः दिक्पतिः पद्मनीनाथः कुशेशयकरो हरिः धर्मरश्मिर्दुर्निरीक्ष्यश् चाण्डांशुः कश्यपात्मजः एभिः सप्ततिसङ्ख्याकैः पुण्यैः सूर्यस्य नामभिः हंसो भानुः सहस्रांशुस्तपनस्तापनो रविः विकर्तनो विवस्वांश्च विश्वकर्मा विभावसुः विश्वरूपो विश्वकर्ता मार्तण्डो मिहिरोंशुमान् आदित्यश्चोष्णगुः सूर्योर्यमाव्रत्नो दिवाकरः द्वादशात्मा सप्तहयो भास्करो हस्करो खगः सूरः प्रभाकरः श्रीमान् लोकचक्षुर्ग्रहेश्वरः त्रिलोकेशो लोकसाक्षी तमोरिः शाश्वतः शुचिः गभस्तिहस्तस्तीव्रांशुस्तरणिः सुमहोरणिः द्युमणिर्हरिदश्वोर्को भानुमान् भयनाशनः छन्दोश्वो वेदवेद्यश्च भास्वान् पूषा वृषा कपिः एकचक्ररथो मित्रो मन्देहारिस्तमिस्रः दैत्यः पापहर्ता च धर्मो धर्मप्रकाशकः
दोषघ्नः चित्रभानुश्च कलिघ्नस्तारक्ष्यवाहनः दिक्पतिः पद्मनीनाथः कुशेशयकरो हरिः धर्मरश्मिर्दुर्निरीक्ष्यश् चाण्डांशुः कश्यपात्मजः एभिः सप्ततिसङ्ख्याकैः पुण्यैः सूर्यस्य नामभिः हंसो भानुः सहस्रांशुस्तपनस्तापनो रविः विकर्तनो विवस्वांश्च विश्वकर्मा विभावसुः विश्वरूपो विश्वकर्ता मार्तण्डो मिहिरोंशुमान् आदित्यश्चोष्णगुः सूर्योर्यमाव्रत्नो दिवाकरः द्वादशात्मा सप्तहयो भास्करो हस्करो खगः सूरः प्रभाकरः श्रीमान् लोकचक्षुर्ग्रहेश्वरः त्रिलोकेशो लोकसाक्षी तमोरिः शाश्वतः शुचिः गभस्तिहस्तस्तीव्रांशुस्तरणिः सुमहोरणिः द्युमणिर्हरिदश्वोर्को हानुमान् भयनाशनः छन्दोश्वो वेदवेद्यश्च भास्वान् पौषा वृषा कपिः एकचक्ररथो मित्रो मन्देहारिस्तमिस्रः दैत्यः पापहर्ता च धर्मो धर्मप्रकाशकः दोषघ्नः चित्रभानुश्च कलिघ्नस्तारक्ष्यवाहनः दिक्पतिः पद्मनीनाथः कुशेशयकरो हरिः धर्मरश्मिर्दुर्निरीक्ष्यश् चाण्डांशुः कश्यपात्मजः एभिः सप्ततिसङ्ख्याकैः पुण्यैः सूर्यस्य नामभिः हंसो भानुः सहस्रांशुस्तपनस्तापनो रविः विकर्तनो विवस्वांश्च विश्वकर्मा विभावसुः विश्वरूपो विश्वकर्ता मार्तण्डो मिहिरोंशुमान् आदित्यश्चोष्णगुः सूर्योर्यमाव्रत्नो दिवाकरः द्वादशात्मा सप्तहयो भास्करो हस्करो खगः सूरः प्रभाकरः श्रीमान् लोकचक्षुर्ग्रहेश्वरः त्रिलोकेशो लोकसाक्षी तमोरिः शाश्वतः शुचिः गभस्तिहस्तस्तीव्रांशुस्तरणिः सुमहोरणिः द्युमणिर्हरिदश्वोर्को हानुमान् भयनाशनः छन्दोश्वो वेदवेद्यश्च भास्वान् पौषा वृषा कपिः एकचक्ररथो मित्रो मन्देहारिस्तमिस्रः दैत्यः पापहर्ता च धर्मो धर्मप्रकाशकः दोषघ्नः चित्रभानुश्च कलिघ्नस्तारक्ष्यवाहनः दिक्पतिः पद्मनीनाथः कुशेशयकरो हरिः धर्मरश्मिर्दुर्निरीक्ष्यश् चाण्डांशुः कश्यपात्मजः एभिः सप्ततिसङ्ख्याकैः पुण्यैः सूर्यस्य नामभिः श्रीस्कन्दपुराणे काशीखण्डे श्रीसूर्यसप्ततिनामस्तोत्रम् श्रीसूर्यार्पणमस्तु। ॐ श्रीसूर्य